नमः। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच श्रीभगवानुवाच इमं विवस्वते योगम् प्रोक्तमाहनमव्ययम् इव स्वानमनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्त मिमं राजर्षयो विदुः सकाले कालीनेह महता योगो नष्टः परन्तप स एवायं मया त्यज्य योगप्रोक्तपुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयात् गमादो प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन कान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्न्यव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः विप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्
न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न सबध्यते कर्मभिर्न सबध्यते एवं ज्ञात्वा कृतं कर्म एवं ज्ञात्वा कृतं कर्म कुर्वैरपि मुमुक्षुभिः कुर्वैरपि मुमुक्षुभिः कुरुकर्मैव तस्मात् त्वं कुरुकर्मेव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति किं कर्म किमकर्मेति तवयोऽप्यत्र मोहितः अवयोऽप्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि ज्ञात्वा मोक्षसे शुभात् यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोद्धव्यं कर्मणो ह्यपि बोद्धव्यं बोद्धव्यं च विकर्मणः बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यम् अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स बुद्धिमान् मनुष्येषु सयुक्तकृत्स्नकर्म सयुक्तकृष्णकर्मकृत् यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं ज्ञानाग्निदग्धकर्माणः तमाहुः पण्डितं बुधाः तमाहुः पण्डितं बुधः त्यक्त्वा कर्मफलासङ्गं त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः नैव किञ्चित् करोमि सः निराशीर्यत चित्तात्मा निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च समसिद्धावसिद्धौ च त्वापि न निबध्यते कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म यज्ञायाचरतं कर्म समग्रं प्रविलीयते समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं दैवमेवापरे यज्ञं योगिनः पर्युपासते योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं ब्रह्माज्ञावपरे यज्ञ यज्ञेनैवोपजुह्वति यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति संयमाग्निषु जुह्वति शब्दादीनिष्यानन्य इंद्रियाग्निषु जुह्वति इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे प्राणकर्माणि चापरे आत्मसंयमयोगाग्नो आत्मसंयमयोगाग्नो जुह्वति ज्ञानदीपिते जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे योगयज्ञ तथा परे स्वाध्यायज्ञानयज्ञाश्च स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः एतयः संसितव्रतः अपाने जुह्वति प्राणम् अपाने जुह्वति प्राणम् प्राणे पानं तथा परे प्राणे पानं तथा परे प्राणायामगति
प्राणापानगतिरुद्ध्वा प्राणायामपरायणः प्राणायामपरायणः अपरिनियताहारः अपरिनियताहारः प्राणान् प्राणेषु प्राणान् प्राणेषु जुह्वति जुह्वति सर्वप्येते यज्ञविदो सर्वपीते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञक्षपितकल्मषः यज्ञशिष्टामृतभुजो यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् यान्ति ब्रह्म सनातनम् नायं लोकोऽस्त्य यज्ञस्य नायं लोकस्य यज्ञस्य धन्यकुरुसत्तमा धन्यकुरुसत्तम एवं बहुविधा यज्ञा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे पुण्या ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्षसे एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञा श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानयज्ञः परन्तप ज्ञानयज्ञपरन्तप सर्वं कर्माखिलं पार्थ सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानम् उपदेशति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोह यज्ञात्वा पुनर्मोह एवं यास्यसि पाण्डव एवं ज्ञास्यसि पाण्डव येन भूतान्यशेषेण येन भूतान्यशेषेण रक्षस्यात्मन्यथो मयि रक्षस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः अपि तेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव सर्वं ज्ञानप्रलेनैव वृजिनं सन्तरिष्यसि वृजिनं सन्तरिष्यसि यथेधांसि समिद्धोऽग्निर् यथैधांसि समग्धोऽग्निर् भस्मसात् कुरुतेऽर्जुन भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशम् नै न ज्ञानेन सदृशम् पवित्रमिह विद्यते पवित्रमेव विद्यते तत्स्वयं योगसंसिद्ध तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति कालेनात्मनि विन्दते श्रद्धावाल्लभते ज्ञानम् श्रद्धावाल्लभते ज्ञानम् तत्परः संयतेन्द्रियः तत्परस्वयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्ति ज्ञानं लब्ध्वा परं शान्ति मचिरेणाधिगच्छति मचिरेणाधिगच्छति अज्ञश्च श्रद्धदानश्च अज्ञस्य श्रद्धधानश्च संशयात्मा विनश्यति